नमो नमः। अद्य वयं पञ्चम पाठस्य द्वितीयं भागं पठामः। पाठस्य नाम कण्टके नैव कण्टकम्। पाठस्य प्रथमभागे अस्माभिः पठितं यत् चञ्चलेन विस्तारिते जाले दौडभाग्यात् एकं व्याघ्रं बद्ध्वा आसीत्। तथा चञ्चलः किं कृतवान् इति पश्यत। स अचिन्तयत् व्याघ्रः मां खादिष्यति, अत एव पलायनं करणीयम्। भावार्थः अस्ति चञ्चलः चिन्तितवान् एषः व्याघ्रः मम भक्षयति, अतः एव अहम् इतः पलायनं करोमि। हिंदी अर्थ, वह सोचा, वह अर्थात चंचल सोचा, व्याघ्र बाघ माम मुझको खादिष्यति, खा लेगा, अतः इसलिए पलायनम करणीयम, भाग ही जाना चाहिए। सचिंतयत इत्यत्र स प्लस अचिंतयत इति सन्धि विच्छेदः। अचिन्तयत् इत्यस्मिन् क्रियापदे चिन्त इति धातु लङ् लकार प्रथम पुरुष एकवचनं चिन्तनम् अकरोत्। खादिष्यति इति अस्मिन् क्रियापदे खाद धातु लिट् लकार प्रथम पुरुष एकवचनं भजनं करिष्यति। अतएव इति अव्ययपदमस्ति। पलायनम् इत्यत्र पलायन इति आकारान्त नपुंसकलिङ्ग शब्दः प्रथमा विभक्ति एकवचनम् अर्थात धावनम्। करणीयम् इत्यत्र करणीये इति आकारान्त नपुंसकलिङ्ग प्रथमा विभक्ति एकवचनम् अस्ति। प्रश्नः, कः चिन्तयत्? सः व्याघ्रः अचिन्तयत्। सः व्याघ्रः किम् अचिन्तयत्? सः व्याघ्रः अचिन्तयत् यत् व्याघ्रः मां खादिष्यति, अतएव पलायनं करणीयम्। कः खादिष्यति? व्याघ्रः खादिष्यति। व्याघ्रः कं खादिष्यति? व्याघ्रः मां खादिष्यति। वाक्ये माम् इति पदं कस्मै प्रयुक्तं? वाक्ये माम् इति पदं चञ्चलाय प्रयुक्तम्। व्याघ्रः मां खादिष्यति इति विचिन्त्य चञ्चलः किं कर्तुं चिन्तयति? व्याघ्रः मां खादिष्यति इति विचिन्त्य चञ्चलः पलायनं कर्तुं चिन्तयति। व्याघ्रः निवेदयत्, भो मानव कल्याणं भवतु ते, यदि त्वं मां मोचयसि तर्हि अहं त्वां न हनिष्यामि। भावार्थः, व्याघ्रः निवेदनं कृतवान्, हे मानव भवतः कल्याणं भवतु, यदि त्वं जालात् बहिः आगन्तुं मम साहाय्यं करिष्यति तर्हि अहं त्वां न मारिष्यामि इति भावार्थ। हिंदी अर्थ, बाघ ने कहा, हे मानव, यदि तुम मुझे जाल से बाहर निकाल दोगे, मुझे छोड़ दोगे, तो मैं तुमको नहीं मारूंगा। निवेदयत् इति अस्मिन् क्रियापदे ने उपसर्ग विदधातु लङ् लकारस्य रूपं वर्तते। अस्य अर्थः भवति निवेदनम् अकरोत्। भो इति सम्बोधनवाचक पदमस्ति। मानव इत्यत्र मानव अकारान्त पुल्लिङ्ग शब्दः प्रथमा विभक्ति एकवचनम् अर्थात् व्याघ्रः। कल्याणम् इत्यत्र कल्याण इति अकारान्त नपुंसकलिङ्ग शब्दः प्रथमा विभक्ति एकवचनम्। भवतु इति अस्मिन् क्रियापदे भू धातु लोट् लकार प्रथम पुरुष एकवचनम् अस्तु इत्यर्थः। ते इत्यत्र युष्मत् इति दकारान्त सर्वनाम शब्दः पुल्लिङ्ग षष्ठी विभक्ति एकवचनम्। त्वम् इत्यत्र युष्मत् दकारान्त सर्वनाम शब्दस्य प्रथमा विभक्ति एकवचनम्। माम् इत्यत्र अस्मत् इति दकारान्त सर्वनाम शब्दस्य द्वितीया विभक्ति एकवचनम्। मोचिष्यसि मुच् धातु निष्प्रत्यय लिट् लकार मध्यम पुरुष एकवचनं मुक्तं करिष्यति। तर्हि इति अव्ययपदमस्ति। अहम् इत्यत्र अस्मद् इति दकारान्त सर्वनाम शब्दः प्रथमा विभक्ति एकवचनम्। त्वाम् इत्यत्र युष्मत् इति दकारान्त सर्वनाम शब्दः द्वितीया विभक्ति एकवचनम् अस्ति। हनिष्यामि इति अस्मिन् क्रियापदे हन् इति धातु लिट् लकारः उत्तम पुरुष एकवचनं मारिष्यामि। कः निवेदयत्? व्याघ्रः निवेदयत्। भो मानवा इति सम्बोधनपदं कस्मै प्रयुक्तं? चञ्चलाय। व्याघ्रः किं निवेदयत्? व्याघ्रः निवेदयत्, भो मानव कल्याणं भवतु ते। किं भवतु? कल्याणं भवतु। कस्य कल्याणं भवतु? ते कल्याणं भवतु। ते इति पदं कस्मै प्रयुक्तं? ते इति पदं चञ्चलाय प्रयुक्तं। का मोचिष्यसि? चञ्चलः मोचिष्यति। चञ्चलः कं मोचिष्यति? चञ्चलः व्याघ्रं मोचिष्यति। कः न हनिष्यति? व्याघ्रः न हनिष्यति। व्याघ्रः कं न हनिष्यति? व्याघ्रः चञ्चलं न हनिष्यति। अस्मिन् वाक्ये अहम् इति पदं कस्मै प्रयुक्तं? अहम् इति पदं व्याघ्राय प्रयुक्तम्। तथा सः
व्याधा व्याघ्रं जालात् बहिः निस्सारयत। व्याघ्रः क्लान्तः आसीत्। भावार्थ तदा चंचला तं व्याघ्रं जालात् बहिः निष्कासितवान्। व्याघ्र श्रांता आसीत्। हिंदी अर्थ तब वह शिकारी बाघ को जाल से निकाल दिया। व्याघ्र बाघ बहुत ही प्यासा था। तदा इति अव्ययपदमस्ति अर्थात तदानीं। स अर्थात चंचलः, व्याधा अर्थात आखेटकः शिकारी, व्याघ्रम अर्थात सिंहम, जालात् इत्यत्र जाल इति आकारान्त नपुंसकलिंग शब्दः पंचमी विभक्ति एकवचनं पाशात् इत्यर्थः। बहिः इति अव्ययपदमस्ति। निस्सारयत् इति अस्मिन् क्रियापदे निर उपसर्ग स्त्री इति धातु निष्प्रत्यय लङ्लकार प्रथम पुरुष एकवचनम् अस्ति। क्लान्त इति एतत् पदं व्याघ्र इति पदस्य विशेषणम् अस्ति। व्याघ्र इति च विशेष्यं वर्तते। क निस्सारयत् स व्याधा निस्सारयत्। स व्याधा कं निस्सारयत्। स व्याधा व्याघ्रं बहिः निस्सारयत्। स व्याधा व्याघ्रं कस्मात् बहिः निस्सारयत्। व्याधा व्याघ्रं जालात् बहिः निस्सारयत्। कः आसीत्। व्याघ्रः आसीत्। व्याघ्रः कीदृशः आसीत्। व्याघ्रः क्लान्तः आसीत्। स अवदत् भो मानव पिपासु अहं नद्या जलम् आनीय मम पिपासां शमय। भावार्थ व्याघ्र उक्तवान् भो मानव अहं पिपासितः अस्मि, त्वं नद्या जलम आनीय मम पिपासां शांतं कुरु। हिंदी अर्थ वह बोला। तो वह अर्थात यहाँ बाघ की बात है। हे मानव पिपासु अहम मैं प्यासा हूँ, नद्या नदी से जलम आनीय जल लाकर मम पिपासा मेरे प्यास को शमया बुझाओ। स अवदत् इत्यत्र सह अवदत् इति अस्य विच्छेदा। स अर्थात व्याघ्र अवदत् इत्यत्र वद धातु लंग लकार प्रथम पुरुष एकवचनम् उक्तवान्। पिपासु इत्यत्र पिपासु इति उकारान्त पुल्लिंग शब्द प्रथमा विभक्ति एकवचनं पिपासितः इत्यर्थः। अहम इत्यत्र अस्मद् इति दकारान्त सर्वनाम शब्दस्य प्रथमा विभक्ति एकवचनं। नद्या इत्यत्र नदी इति इकारान्त स्त्रीलिंग शब्द पंचमी विभक्ति एकवचनम् अर्थात नदीना। जलम इत्यत्र जल इति अकारान्त नपुंसकलिंग शब्द द्वितीय विभक्ति एकवचनम् अर्थात नीरम। आनीय इत्यत्र उपसर्ग नी धातो ल्यप प्रत्यय। मम इति अस्मद् दकारान्त सर्वनाम शब्दस्य षष्ठी विभक्ति एकवचनं व्याघ्रस्य। पिपासाम इत्यत्र पिपासा इति आकारान्त स्त्रीलिंग शब्द द्वितीय विभक्ति एकवचनं। शमय इति अस्मिन् क्रियापदे शम धातु लोट लकार मध्यम पुरुष एकवचनं च वर्तते। शान्तं कुरु इत्यर्थः। कः अवदत्। स अवदत्। स व्याघ्रः किमवदत्। स अवदत् भो मानव पिपासु अहं नद्या जलम् आनीय मम पिपासां शमय। भो मानव इति संबोधनं कस्य कृते। भो मानव इति संबोधनं चंचलस्य कृते। भो मानव पिपासु अहम् इति वाक्यं कः कं प्रति वदति। भो मानव पिपासु अहम् इति वाक्यं व्याघ्रः चंचलं प्रति वदति। शमया अर्थात शमनीया। का शमनीया। पिपासा शमनीया। वाक्ये मम इति पदं कस्मै प्रयुक्तं। वाक्ये मम इति व्याघ्राय प्रयुक्तं। किं कृत्वा मम पिपासा शमनीया। जलमानीय मम पिपासा शमनीया। व्याघ्रः जलं पीत्वा पुनः व्याधम् अवदत् शान्ता मे पिपासा, साम्प्रतं बुभुक्षितो अस्मि, इदानीम् अहं त्वां खादिष्यामि। भावार्थ व्याघ्रः जलपानं कृत्वा पुनः उक्तवान् अधुना मम तृषा शान्ता जाता। अधुना अहं क्षुधया पीड़िता अस्मि, इदानीम् अहं त्वां भक्षिष्यामि। बाघ जल पीकर पुनः शिकारी को बोला मेरी प्यास बुझ गई, अभी मैं भूखा हूँ और अब मैं तुमको खाऊंगा। व्याकरणांश पीत्वा इत्यत्र पा धातु त्वा प्रत्यय अर्थात पानम कृत्वा। व्याधम इत्यत्र व्याध इति अकारांत पुल्लिंग शब्द द्वितीय विभक्ति एकवचनम अर्थात चंचलम। अवदत् वद इति धातु लंग लकार प्रथम पुरुष एकवचनम। शांता इत्यत्र आकारांत स्त्रीलिंग शब्द प्रथमा विभक्ति एकवचनम अर्थात समाप्ता।
पिपाशा इत्यत्र पिपाशा इति आकारान्त स्त्रीलिंग प्रथमा विभक्ति एकवचनम् अर्थात तृषा साम्प्रतम इदानीम इत्यर्थः। साम्प्रतम इति अव्ययपदम् इदानीम। बुभुक्षिता इत्यत्र बुभुक्षित आकारान्त पुल्लिंग प्रथमा विभक्ति एकवचनम् क अवदत् व्याघ्र अवदत् व्याघ्रा कम अवदत् व्याघ्र व्याधम अवदत् व्याघ्रा किं कृत्वा व्याधम अवदत् व्याघ्र जलं पीत्वा व्याधम अवदत् व्याघ्रा जलं पीत्वा व्याधम किम अवदत् व्याघ्रा जलं पीत्वा व्याधम अवदत् शान्ता मे पिपासा इति। जलं पीत्वा व्याघ्र किम अवदत् जलं पीत्वा व्याघ्र अवदत् बुभुक्षितो अस्मि अधुना त्वां खादिष्यामि। व्याघ्र चञ्चलम् इदानीं खादिष्यति। एतत् श्रुत्वा चञ्चलः किं कृतवान् चञ्चलः उक्तवान् अहं त्वत्कृते धर्मम् आचरितवान् त्वया मिथ्यं भणितं त्वं मां खादितुम् इच्छति। भावार्थः अस्ति चञ्चलः अवदत् अहं तव कृते धर्मस्य पालनं कृतवान् परन्तु त्वया असत्यम् उक्तं त्वं माम् एव भक्षितुम् इच्छसि। चंचल ने बाघ की बातें सुनकर कहा मैंने तुम्हारे लिए धर्म का आचरण किया तुमने झूठ कहा तुम मुझको खाना चाहते हो। उक्तवान इत्यत्र वच इति धातु त्वतु प्रत्यय तकारांत पुल्लिंग शब्द प्रथमा विभक्ति एकवचन त्वत्कृते इति अव्ययपदं तव कृते आचरितवान इति आंग उपसर्ग चर धातु तुतु प्रत्यय नकारांत पुल्लिंग शब्द प्रथमा विभक्ति एकवचनम् आचरणं कृतवान इत्यर्थः। त्वया इत्यत्र युष्मत् इति दकारांत सर्वनाम शब्द तृतीया विभक्ति एकवचनम् मिथ्या इति अव्ययपदम् असत्यं भणितम् इत्यत्र भणित इति आकारांत नपुंसकलिंग शब्द प्रथमा विभक्ति एकवचनम् माम इत्यत्र अस्मत् इति दकारांत सर्वनाम शब्दः द्वितीया विभक्ति एकवचनम् खादितुम् इत्यत्र खाद धातु तुमुन् प्रत्यय मुक्षयितुम् इच्छसि इत्यस्मिन् क्रियापदे इच्छ धातु लट् लकार मध्यम पुरुष एकवचनम् अस्ति। कः आचरितवान् अहम् आचरितवान् चञ्चलः किम् आचरितवान् धर्मं चञ्चलः धर्मम् आचरितवान् चञ्चलः कस्य कृते धर्मम् आचरितवान् चञ्चलः व्याघ्रस्य कृते धर्मम् आचरितवान्। केन भणितं त्वया भणितं त्वया कस्मै प्रयुक्तं व्याघ्रं व्याघ्रेण किं भणितं व्याघ्रेण मिथ्या भणितं। क इच्छति व्याघ्र इच्छति व्याघ्रा किम् इच्छति व्याघ्र चञ्चलं खादितुम् इच्छति। त्वं मां खादितुम् इच्छसि इति क वदति त्वं मां खादितुम् इच्छसि इति चञ्चलः वदति। त्वम् इति पदं कस्मै प्रयुक्तं वाक्ये इति पदं व्याघ्राय प्रयुक्तं माम् इति पदं कस्मै प्रयुक्तं माम् इति पदं चञ्चलाय प्रयुक्तम्। पुनः व्याघ्र अवदत् अरे मूर्ख सर्वस्वार्थं समीहते पृच्छ कम अपि। हिंदी अर्थ बाघ ने कहा कि सभी यहाँ स्वार्थी हैं तुम किसी से भी पूछ लो। व्याघ्र अवदत् अरे मूर्ख क्षुधार्ताय किमपि अकार्यं न भवति सर्वस्वार्थ समीहते। व्याघ्र बाघ ने कहा अरे मूर्ख इति संबोधन पदम क्षुधार्ताय भूख के लिए किम अपि अकार्यम न भवति कुछ भी अकार्य नहीं है यानी भूख के लिए कुछ भी किया जा सकता है कुछ भी नहीं करने योग्य नहीं है। सर्वस्वार्थ समीहते सभी स्वार्थी हैं। व्याघ्र बाघ अवदत्त बोला अरे मूर्ख संबोधन पद चंचल के लिए भूख के लिए कुछ भी अकार्य नहीं है नहीं करने योग्य नहीं है सभी स्वार्थी हैं। अत्र अवदत्त इति क्रियापदमस्ति वधधातु लङ्लकार प्रथम पुरुष एकवचनमस्ति अरे मूर्ख इति संबोधनपदमस्ति चंचलाय इति प्रयुक्तं क्षुधार्ताय क्षुधा प्लस आर्ताय। अत्र चतुर्थी विभक्ति अस्ति भूख के लिए किमपि किम प्लस अपि कुछ भी अकार्यम नहीं करने योग्य अकार्यम नहीं करने योग्य न भवति नहीं होता है। भवति भूधातु लट्लकार प्रथम पुरुष एकवचनम सर्वः सर्वत्र स्वार्थम स्वस्य अर्थम स्वस्य कल्याणम समीहते इच्छन्ति। समीहते इति सम उपसर्ग ई धातु
लट् लकार आत्मनेपदम अस्ति, यानी सभी स्वार्थी हैं। व्याघ्र किम अवदत्? व्याघ्र अवदत्, अरे मूर्ख, क्षुधार्ताय किमपि न कार्यं सर्वं स्वार्थं समीहते। इति पञ्चमपाठस्य द्वितीयभागम् अग्रिमभागे पुनः मिलामः। धन्यवादः।